लिब्रे आफीस् क्याल्क् मध्ये क्याल्क् इत्येतेषां परस्परयोजनबोधकं प्रशिक्षणं प्रति स्वागतम्। अस्मिन् प्रशिक्षणे वयम् अधोनिर्दिष्टान् अभ्यसामः। क्याल्क् मध्ये अन्यपत्राणां रेफरेन्स्, हैपर्लिंक् इत्येतेषाम् उपयोगः। अत्र उबुन्तु लिनक्स् इत्यस्य 1004 तमम् आवृत्तिं, लिब्रे आफीस् सूट् इत्यस्य 334 तमम् आवृत्तिं च उपयुञ्जामहे। लिब्रे आफीस् क्याल्क् भवतां कृते अन्यस्मिन् पत्रे विद्यमानं कोशं वर्तमानपत्रे रेफरेन्स् कर्तुं, यदि स्प्रेड्शीट् द्वयं रक्षितमस्ति तर्हि अन्यस्मिन् स्प्रेड्शीट् मध्ये विद्यमानं कोशमपि रेफरेन्स् कर्तुं च अवकाशं प्रदास्यति। पर्सनल फाइनान्स trackerओड्स् उद्घाटयन्तु। अस्माकं सञ्चिकायाः शीत् 1 मध्ये पर्सनल फाइनान्स ट्रैकर स्प्रेड्शीट् अस्ति। स्पेन्ट् रिसीव्ड स्तम्भयोः अहं कानिचन मौल्यानि योजितवान् अस्मि। कोस्ट स्पेन्ट् इत्यस्य अधोभागे विद्यमानानाम् अंशानां सङ्कलितमौल्यं क्रमेण अन्विषामः। C9 कोशं नुदामः। किञ्च समचिह्नं सम् इति सूत्रं बन्धकस्य अन्तः C3 विवरणात्मकचिह्नं C7 इति च लिखामः। अनन्तरं Enter कीलं नुदामः। D9 कोशं नुत्वा प्राक्तनमेव सूत्रमुपयुज्य सङ्कलितमौल्यम् अन्विषामः। इदानीं सेल् रेफरेन्सिंग् उपयुज्य नूतन स्प्रेड्शीट् मध्ये कोस्ट स्पेन्ट् इति द्वयोः अधोभागे विद्यमानानाम् अंशानां सङ्कलितमौल्यं प्रदर्शयामः। शीत् 2 ट्याब् नुदामः। इदानीं नूतनं पत्रम् उद्घाटितमस्ति। A1 कोशं नुत्वा तत्र कम्पोनेंट इति शीर्षिकां लिखन्तु। B1 कोशं नुत्वा तत्र बैलेन्स इति शीर्षिकां लिखन्तु। शीर्षिकायाः अधः अंशानां नामानि लिखामः। A3 कोशं नुत्वा तत्र कोस्ट्स् इति लिखित्वा Enter कीलकं नुदन्तु। कोस्ट्स् अधोभागे स्पेन्ट् इति अंशं A4 कोशे लिखन्तु। इदानीं रिक्तं B3 कोशं नुदन्तु। कोस्ट स्पेन्ट् इति शीर्षकद्वयस्य अधः क्रमेण विद्यमानयोः B3 B4 कोशयोः शीत् 1 मध्ये यथा गणितं कृतं तथैव सम्पूर्णं सङ्कलितमौल्यं प्रदर्शितमस्ति। एतद् रेफरेन्स् तः एव साध्यम्। B3 कोशे रेफरेन्स् कर्तुम् इन्पुट् पङ्क्तेः पार्श्वस्थं समचिह्नं नुदन्तु। सम्प्रति शीत् ट्याब् मध्ये विद्यमानं शीत् 1 नुदन्तु। अस्मिन् पत्रे वयं कोस्ट्स् इति शीर्षिकायाः अधोभागस्थं सङ्कलितमौल्यसहितं C9 कोशं नुदामः। इन्पुट् पङ्क्तौ शीत् 1 डोट् C9 इति प्रदर्शितं पश्यामः। इन्पुट् पङ्क्तेः पार्श्वस्थं अन्वेषकचिह्नं नुदन्तु। शीत् 1 ट्याब् मध्ये विद्यमानानां कोस्ट्स् शीर्षिकायाः अधोभागस्थदत्तांशानां सङ्कलितमौल्यं शीत् 2 ट्याब् मध्ये विद्यमाने B3 कोशे स्वयं प्रदर्शितमस्ति। एवमेव अन्येषामपि दत्तांशानां सङ्कलितमौल्यं रेफरेन्सिंग् तः प्रदर्शयितुं शक्नुमः। अधिकदत्तांशयुक्तपत्राणां दत्तांशान् सङ्क्षेपयितुमपि रेफरेन्सिंग् उपयोक्तुं शक्यते। इदानीं क्याल्क् शीट् मध्ये हैपर्लिंक् रचयितुम् अभ्यसामः। भवन्तः हैपर्लिंक् इत्येतत् स्प्रेड्शीट् अन्तस्थप्रदेशेभ्यः विविधसञ्चिकाभ्यः अन्यत् वेबसाइट् प्रति अपि गन्तुम् उपयोक्तुं शक्नुवन्ति। पर्सनल फाइनान्स trackerओड्स् अन्तः शीत् 1 मध्ये पर्सनल फाइनान्स ट्रैकर, शीत् 2 मध्ये इतरे अंशाः लभ्याः। इदानीं शीत् 1 तः शीत् 2 प्रति एतान् नयामः। आदौ शीत् 1 ट्याब् नुदन्तु। तत्र B14 कोशं नुदन्तु। शीत् 2 इति च लिखन्तु। इन्पुट् पङ्क्तौ शीत् 2 इति प्रदर्शितमस्ति। इन्पुट् पङ्क्तिस्थं शीत् 2 इत्येतत् चिन्वन्तु। चयनानन्तरं टूल बार मध्ये विद्यमानं हाइपरलिंक चित्रकं नुदन्तु। हाइपरलिंक संवादपेटिका दृश्यते। वामपार्श्वे विद्यमानं डॉक्युमेंट विकल्पं नुदन्तु।
संवादपेटिकायाः टार्गेट इन् डॉक्युमेंट चित्रकं नुदन्तु। टार्गेट इन् डॉक्युमेंट संवादपेटिका दृश्यते। इदानीं शीत् विकल्पस्य पार्श्वस्थं सङ्कलनचिह्नं नुदन्तु। प्रदर्शितसंवादपेटिकायां विद्यमानं शीत् 2 इति विकल्पं नुदन्तु। अप्लाई कीलकं नुत्वा क्लोज़ कीलकं नुदन्तु। इदानीं हाइपरलिंक संवादपेटिकायां अप्लाई पुनः क्लोज़ क्रमेण नुदन्तु। शीत् 1 ट्याब् पुरतः आयाति, यत्र च एकस्मिन् कोशे शीत् 2 इति लिखितं भवति। इदानीं शीत् 2 इति लेखस्य उपरि नुदन्तु। तदा भवन्तः कोस्ट्स् प्रति बैलेन्स यत्र लिखितं वर्तते तत्र गच्छन्ति। वयमिदानीं हाइपरलिंक रचितवन्तः। हाइपरलिंक निष्कासयितुं तत्सहितं शीत् 2 लेखं चिनुमः। मौस् इत्यस्य दक्षिणकीलकं नुदन्तु। तत्रत्य कान्टेक्स्ट सूचीतः डिफॉल्ट् फार्मेटिंग विकल्पं नुदन्तु। इदानीं तत् पठ्यं हाइपरलिंक नास्ति। इदानीं तत् एकस्मिन् लेखे विद्यमानं सामान्यपठ्यमात्रम्। इदानीम् अस्मत्कृतपरिवर्तनानि यथापूर्वं कुर्मः। अत्र इदं लिब्रे आफीस् क्याल्क् विषयकं प्रशिक्षणं समाप्तं भवति। अत्र वयं क्याल्क् मध्ये विभिन्नपत्राणां कृते रेफरेन्स् कर्तुं, क्याल्क् मध्ये हाइपरलिंक उपयोक्तुं ज्ञातवन्तः। अधः विद्यमाने लिंक मध्ये उपलभ्यं चलच्चित्रं पश्यन्तु। एतत् स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इत्यस्य सारांशं दर्शयति। यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यन्तु। स्पोकेन ट्यूटोरियल् टीम पाठमिममुपयुज्य कार्यशालां चालयति। ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति। अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम्। स्पोकेन ट्यूटोरियल् प्रोजेक्ट् टाल्क् तो a टीचर इति परियोजनायाः भागः अस्ति। इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था ICT MHRD भारतसर्वकारः इत्यस्य माध्यमेन समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। अस्य पाठस्य अनुवादकः प्रज्वलः, अपि च प्रवाचकः IIT बाम्बे तः वासुदेवः। धन्यवादः।